दशक 91 भक्तिमहत्त्वं वृत्तं श्रद्धरा श्रीकृष्ण त्वत्पदोपासनमभयतमं बद्धमित्यार्थदृष्टेः मर्त्यस्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीदानिह भजनविधीन् आस्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरभिमनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापि स्वपाकस्त्वयि निहितमनः कर्मवागिन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदात् विप्रवर्यः भीतिर्नामद्वितीयात् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यदा शक्तिबुद्ध्या निरुन्ध्या माया विद्येतु तस्मिन् पुनरभिन तथा भाति मायादिनाथं तं त्वां भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्या भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्कमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रिय इव जगति श्रीमतां सङ्कमेन तत्सङ्गो देव भूयात् मम खलु सततं तन्मुखात् उन्निषद्भिः त्वन्माहात्म्यप्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावतिकबहुमतिर्जन्मकर्माणि भूयो गायन् क्षेमाणि नामान्यपि तदुभयतः प्रधृतं प्रधृतात्मा उद्यद्दासः कदाचित् कुहचिदभिरुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् अयि कुरु करुणा लोकबाह्यच्छरेयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान्मृगादि मत्यान् मित्राणि शत्रूनपि यमितमतिः त्वन्मया ज्ञानमानी त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुत्रिडाद्यैः भवसरणिभवैः त्वन्निलीनाशयत्वाद् छिन्दा सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्बः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्वावबोधाद् ज्योत्स्नाभिस्त्वन्नकेन्दोः अधिकशिशिरितेन आत्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्यस्मृतिसमधिगतौ नातिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमदिषु कृपा द्वित्सु भूयादुपेक्षा अर्चायामासमर्चा कुतुकमुरुतर श्रद्धया वर्ततामि त्वत्संसेवी तथापि धृतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मा बलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्मा अयि भुवनपते कल्पते तत्प्रशान्त्ये त्वत्पादे भक्तिरेवेत्यवदधि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्वलमुदितविवेकोऽहम् आचार्यवर्याद् लब्ध्वा तद्रूपतत्त्वं
गुणचरितकथाद्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिताहे तस्यायां पूर्वरङ्कः पवनपुरपते नाशयाशेषरोगान् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशक 92 कर्म मिश्र भक्ति वृत्तं स्रग्धर वेदै सर्वाणि कर्माण्यफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्मवाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगः तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपा दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैः अपि च विरचितैः शक्तितो भक्तिपूदैः नित्यं वर्यां सपर्यां विदधत् अयि विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्राः त्वत्कदादिश्रवणविरहिताः आसतां ते दयार्हाः त्वत्पादासन्नयाता द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वाम् अनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृता माम् पापोऽयं कृष्णरामेत्यभिलपति निजं गुहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकदनीयानि मे विघ्नितानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्तं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमती तादृशं मा कृता मा स्वेदच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृत्सुवाद्यङ्गिदम् अरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्द्रमार्गैः विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैः इह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलद न चिराद् त्वत्प्रसादं भजन्ते जाता स्त्रीधा कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जाता विषयविषरसैः मा विभो वञ्चयास्मान् भक्तास्तावत् कलौ स्युः द्रमिलभुवि ततो भूरिशस्तत्र चोचैः कावेरीं ताम्रवर्णीम् अनुकिल कृतमालां च पुण्यां प्रदीचीं हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्जत्प्रसं त्वयि आशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवा दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्टगड्गोऽपि न विनिहतवान् सारवेदी गुणांशाद् त्वत्सेवाद्याशु सिद्ध्येत् असति घनतता त्वत्परे चैषभीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र हा शिक्षयैनम् गङ्गा गीता च गायत्रपि च तुलसिका गोपिका चन्दनं तद् सालग्रामाभिपूजा
परपुरुष तदैकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्यै कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिददुर्षयः तेषु मां सज्जयेताः देवर्षीणां पितॄणाम् अपि न पुनर्णी किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वा शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्ततापा पवनपुरपते वृन्दी भक्तिं प्रणीयाः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशका 93 24 गुरुस् वृत्तं स्रग्धरा बन्धुस्नेहं विजह्या तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमभिजगद्वीक्ष्य मायाविलासं नानात्वाद्भ्रान्तिजन्या सति खलु गुणदोषावबोधे विधिर्वा व्यासेथो वा कथं त्वयि निहितमतेः वीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्ध्यनन्दाः तेभ्यो विज्ञानवत्वात् पुरुषैः वरः तज्जनिर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदविचरिपुः यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुः लोकवृत्ते विभूमन् सर्वाक्रान्ता विभूमिः न हि चलति ततः सत्क्षमां शिक्षयेयम् गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीराद् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद् भातु निर्लेपता च स्वच्छस्यां भावनोऽहं मधुर उदगवत् वह्निवन्मास्म गृह्णा सर्वानीनोऽभिदोषं तरुषु तमिव मां सर्वभूतेष्ववेया पुष्टिर्नष्टिकलाना शशिनैव तनोः नात्मनोऽस्तीति विद्या तोयादिव्यस्तमार्ताण्डवद् अपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्व्यादात् पुत्रप्रणयमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नन् सहेय क्षुदमभिशयुवद् सिन्धुवत् श्यामगाधः मापप्तं योषिदादौ शिखिनिसलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वत् धनचयनवशाद् माहमीश प्रणेशम् मा बध्यासं तरुण्या गजैव वशया नार्जयेयं धनौकं हर्तान्यस्तं हि माध्वी हरैव मृगवत् मामुहं ग्राम्यगीतैः नात्यासज्येय भोज्ये जशैव बलिशे पिङ्कलावन्निराशः सुप्या भर्तव्ययोगा कुरर इव विभो सामिशो निर्नहन्यै वर्तेयत्यक्तमानः सुखमधिशिशुवद् निस्सहायच्छरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुध्ये परमिषु कृतिव क्ष्मावृदायानघोषं गेहेष्वन्यप्रणीतेषु अहिरिव निवसान्युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं
क्षपयसि जगदित्यूर्णनाभात् प्रतीया त्वच्छिन्दा त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विद्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषाद् हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोः गेहे वित्ते कलत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति सोऽयं मन्येषु नो वा परमिह वरदः साम्प्रतं चाक्षिकर्ण त्वज्जिह्वाद्य विकर्षन्त्यवशमतैत कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्ठा कुरु तव पदपङ्गेरुहे पङ्कजाक्ष नूनं नानाभवान्ते समधिगतममुं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्त मामाक्षिपविषयरसे पाहि मां मारुतेश गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशक 94 तत्त्वज्ञानोत्पत्ति वृत्तं स्रग्धर शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यापकतमखिल व्याप्तमावेदयन्ते नानात्वस्तौल्यकार्ष्यादितु गुणजवपुः सङ्कदोऽध्यासितं ते वह्नेर्दारुप्रभेदेषु इव महदनुदा दीप्तदा शान्तदादी आचार्याख्य अधरस्तारणि समनुमिलच्चिष्यरूपोत्तरारण्या वेदोद्भासितेन स्फुटतर परिबोधाग्निना दह्यमाने कर्माणि वासना तत्कृततनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्याशिखिनि च विरते त्वन्मयी कल्पवस्था एवं त्वत्प्राप्तिदोन्यो न हि खलु निखिल क्लेशहानेरुपायः नैकान्तात्यन्तिकास्ति कृषिवदगदः षड्गुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमपताः तत्फलान्यप्यवाप्ताः मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्दा विषादात् त्वल्लोकादन्यलोकः क्वनुभयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोके विन सुखवसतिः पद्मभू पद्मनाभ एवं भावे त्वदन्मार्जित बहुतमसा काकता नारगाण तन्मे त्वं छिन्दिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो यादार्त्यात् त्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्या तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च विदा तावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान् नापरो निर्व्यथात्मा जीवन्मुक्तत्वमेवं विदमिति वचसा किं फलं दूरदूरे तन्नामा शुद्धबुद्धेः न चलकुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषिष्ठा त्वयि कृतसकल प्रार्पणं भक्तिभारं येन स्यामं छु किञ्चित् गुरुवचनमिलत् त्वत्प्रबोधस्त्वदात्मा
शब्दब्रह्मण्यपीह प्रयतितमनसः त्वां न जानन्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिम् यस्यां विश्वाभिरामाः सकलमलहराः दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं प्रियासम् यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावः त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्क्रि प्रियजनसतसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुतिगुणः कर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तत्तव समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसित चतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्ततां भक्तियोगः ऐक्यं ते दानहोमव्रतनियमतपः साङ्ख्ययोगैर्दुरावं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वभि बहुमनुषी भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते। दशक 95 ध्यानयोगं वृत्तं स्रग्धरा आदौ हैरण्यगर्भी तनुमविकलजीवात्मिकामास्तिदस्त्वं जीवत्वं प्राप्य मायागुणगणखचितो वर्तसे विश्वयोने तत्रोत्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधे विभूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा चित्तं तावत् गुणाश्च ग्रथितमिह मितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरोऽपि न्यगादीत् सन्धिश्रेयांसि भूयांस्यभिरुचिविदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ताः बहुविधगतयः कृष्ण तेभ्यो भवेयुः त्वं चाचख्यादसख्ये ननु महिततमो श्रेयसां भक्तिमेका त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषा सम्मदकेन वा स्यात् त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युदाशस्य चाशाः सर्वास्यु सौख्यमय्यः सलिलकुहरगस्येवतोयैकमय्यः सोऽयं कल्वीन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः न काङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैः इन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्ताच्च
प्राचीर्दीपिदाक्षी दहति किल यथा भूरिदारुप्रपञ्चं त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदक्वेन्द्रियाणाम् चित्ताद्रीभावमुच्चैः वपुषि च पुलगं हर्षबाष्पं च हित्वा चित्तं शुद्ध्येत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः त्वद्गादास्वाद सिद्धाञ्जन सततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तदाभ्यस्तया तर्ककोट्या ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र न्यस्ताक्षपूरगादेः जितपवनपदचित्तपद्मं त्वाञ्जम् ऊर्ध्वाग्रं भावयित्वा रविविदुषिकिनः संविचिन्त्योपरिष्टाद् तत्रस्थं भावयित्वा सजलजलधर श्यामलं कोमलाङ्गम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्टलं मन्दहासस्यन्दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्बोरुगललितपदं भावयेऽहं भवन्तम् सर्वाङ्गेष्वङ्करङ्गकुतुकमिति मुहुर्धारयन्नीशचित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्तहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्मन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् इत्थं त्वद्ध्यानयोगे सदि पुनरनिमाद्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तं विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।